सहनावतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावतीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। हरि ओम श्री गुरुभ्यो नमः। हरि ओम। नमः सर्वेभ्यः। कथं सन्ति सर्वे? कुशलं वा? उत्तमम् उत्तमम्। गतकक्षायां समासस्य स्थूलतया परिचयः जातः। तर्हि तस्य विषये पुनरेकवारं तत्र तं दृष्ट्वा अग्रे सरेम। एकनिमिषं मम स्क्रीन् शेर् करोमि। हरि ओम्। हरि ओम् हरि ओम्। तत्र इंटरनेट् मध्ये अपि काचित् प्रति अस्ति तत्र समासस्य विषये, प्रायः सुनीता महोदया प्रेषितवती। तदेव अत्र दर्शयन् अस्मि। दृश्यते वा? आं महोदय। तर्हि एतस्य दीर्घ अध्ययनम् अनन्तरं कुर्मः। तर्हि प्राथमिकतया ये विषयाः अत्र सन्ति तान् वयं दृष्टवन्तः। समासस्य विषये पुनरेकवारं वदामि मुख्यविषयाः के इति। एकं तु अस्ति समासः सुबन्तानां भवति, तथैव द्वयोः सुबन्तयोः समासः, यथा अत्र उदाहरणमस्ति राज्ञः पुरुषः राजपुरुषः। तथैव कस्मिंश्चित् अपि वाक्ये येषां पदानां परस्परान्वयः भवति तेषामेव समासः। उदाहरणार्थम् अत्र एकं वाक्यमस्ति, वाक्यद्वयं योजयित्वा एकं वाक्यमेव कृतमस्ति। अत्र भवति दर्शनं राज्ञः पुत्रः चोरस्य धावति। तर्हि राज्ञः दर्शनं भवति, चोरस्य पुत्रः धावति। इत्यस्मिन् वाक्ये राज्ञः पुत्रः अनयोः पदयोः न कोऽपि परस्परान्वयः, तस्मात् कारणात् तयोः समासः न भवतु। तथैव अनन्तरं पूर्वपदम् उत्तरपदम् एतयोः व्याख्या अपि कृता अस्ति। पूर्वत्र श्रूयमाणं पदं पूर्वपदम्, उत्तरत्र श्रूयमाणं पदम् उत्तरपदं। तत्र यत् पदं पूर्वं श्रूयते तदेव पूर्वपदम्। यथा चोरभयम्, अत्र चोर इति पूर्वपदं, भयम् इति उत्तरपदम्। तथैव अन्यः एकः विषयः, समस्तपदे प्रातिपदिकरूपेण पूर्वपदम् उत्तरपदं स्थितं भवति। यथा उदाहरणार्थं शास्त्रे निपुणः इति किमपि वाक्यं चिन्तयतु। अत्र शास्त्रे इति यद्यपि सप्तमी विभक्त्यन्तं पदं, तर्हि तस्य प्रातिपदिकं शास्त्र। निपुणः इत्यत्र यद्यपि निपुणः इति प्रथमा विभक्ति एकवचनान्तं पदं, तर्हि तत्र प्रातिपदिकं निपुण। द्वयोः प्रातिपदिकयोः मेलनेन शास्त्र निपुण इति नूतन प्रातिपदिकं, तस्य च प्रथमा विभक्तिरूपं शास्त्रनिपुणः। अन्ये अपि विभक्तिरूपाणि भवितुम् अर्हन्ति, शास्त्रनिपुणः, शास्त्रनिपुणो, शास्त्रनिपुणाः इत्यादयः। वदतु। प्रातिपदिकं द्वयम् अस्ति, मध्ये किमर्थं नी प्रत्ययः अपि अस्ति? अन्तिमे शास्त्र प्लस नी प्लस निपुण प्लस। तर्हि अत्र प्रयोजनं किमस्ति? शास्त्रे इति पदं सप्तम्यन्तं पदं, सप्तमी पदस्य सुप् प्रत्ययः अस्ति ङि इति। यथा सुप् इति समास पदम् अन्तिमे एव, निपुणस्य अन्तिमे एव तादृशं प्रत्ययः आगच्छति किल। सः एव विषयः। यद्यपि शास्त्रे इत्यत्र शास्त्र इति प्रातिपदिकं ङि इति सुबन्तप्रत्ययः अस्ति, तर्हि ङि इति सुबन्तस्य निष्कासनं, केवलं शास्त्र इत्यस्य एव ग्रहणं। तथैव निपुणः इत्यत्र निपुण इति प्रातिपदिकं, स इति सुबन्तप्रत्ययः, स इत्यस्यपि निष्कासनं। स एव विषयः। कः प्रश्नः तत्र? अस्तु। And after the samasa shastra nipunah, so uttarapadasya vachanam
उत्तरपदस्य like शास्त्रनिपुणः, right? शास्त्रे was सप्तमी विभक्ति, निपुणः is प्रथमा विभक्ति, whereas समास is प्रथमा विभक्ति. समस्त प्रातिपदिकस्य किमपि विभक्तिः नास्ति, कापि विभक्तिः नास्ति. समस्त प्रातिपदिकस्य Not the प्रातिपदिकस्य, but after that. सत्यं, शब्दस्य तु प्रथमा विभक्त्यन्तं रूपं. प्रथम, okay. सत्यं सत्यम्, एकवचनरूपं. तथैव अनन्तरं स्वपदविग्रहः अस्वपदविग्रहः इति विग्रहवाक्यानां द्वौ भेदौ. स्वपदविग्रहः इत्युक्ते समासघटकपदसहितं वाक्यम्. उदाहरणार्थं ग्रामगतः इति समासः. तर्हि एतस्य पदस्य विग्रहः कथं भवितुम् अर्हति? ग्रामं गतः इत्यस्मिन् विग्रहे यानि पदानि सन्ति तानि पदानि साक्षात् समस्तपदे अपि दृश्यन्ते. तस्मात् कारणात् एषः विग्रहः स्वपदविग्रहः. अन्यत् उदाहरणमस्ति उपकृष्णम् इत्यस्य अर्थः अस्ति कृष्णस्य समीपं, किन्तु समीपम् इति पदं नास्ति, समासे साक्षात् नास्ति. नास्ति. सः एव विषयः. तर्हि अस्माकं मुख्यविषयः अस्ति समासस्य भेदाः के इति. तर्हि प्रायः प्रामुख्येन समासस्य द्वौ भेदौ, केवलसमासः, विशेषसमासः. केवलसमासस्य विषये अस्माभिः किमपि बहु चर्चनीयं नास्ति. केवलम् अस्माकं ज्ञानं भवेत् इत्यस्मात् कारणात् एव एतस्य एकवारं परीक्षणं कुर्वन्तु. केवलसमास इत्युक्ते यत्र समासः तु अस्ति किन्तु तस्य विषये अन्यत् किमपि उक्तं नास्ति. कीदृशः समासः इति? भूतपूर्वः इति समस्तपदमस्ति किन्तु तस्य विभजनं कृतं नास्ति. स एव विषयः. विशेषसमासाः चतुर्धा. तत्पुरुषः बहुव्रीहि द्वन्द्वः अव्ययी भावः इति. So in केवल समास, sorry महोदय, क्षम्यतां. So in केवल समास for पूर्वं भूतः, पूर्वम् is the प्रथम शब्द. तर्हि तादृशम् इत्यत्र किमपि कृतं नास्ति इत्यस्य चिन्ता एव मास्तु महोदय. केवलसमासः इत्युक्ते किम् इत्यस्य चिन्ता एव मास्तु इदानीम्. अस्माकं विषयः अस्ति विशेषसमासः. तस्य चतुर्धा सः समासः. तेषामपि अन्ये भेदाः सन्ति. तस्य विषये अपि चिन्ता मास्तु. मुख्यतया मम वक्तव्यं किमस्ति इत्युक्ते एते चत्वारः समासाः सन्ति चेत् कथं वा तस्य अभिज्ञानं भवेत् इति. उदाहरणार्थम् उत्तरपदार्थप्रधानः, उत्तरपद अर्थप्रधानः. उत्तरपदं किं, पूर्वपदं किम् इति तु वयं जानीमः. तर्हि उदाहरणार्थं कर्मकुशलः इत्यस्मिन् समासे कर्मकुशलम् इति अस्ति. तर्हि पूर्वपदं कर्म, उत्तरपदं कुशलः, कुशलः इति. अनयोः कस्य पदस्य प्राधान्यम् इति प्रश्नः. तर्हि प्राधान्यं कस्य अस्ति अत्र? कुशल इत्यस्य एव खलु, उत्तरपदस्य. उत्तरपदस्य यः अर्थः तस्य प्राधान्यं. तस्मात् कारणात् उत्तरपद अर्थप्रधानः, उत्तरपदार्थप्रधानः तत्पुरुषः. तस्य विपरीतम् अस्ति पूर्वपदार्थप्रधानः, यत्र पूर्वपदस्य प्राधान्यम्. इत्यस्य उदाहरणस्य किमपि बहु अर्थः यद्यपि न लभ्यते इदानीं, चिन्ता मास्तु. तर्हि यत्र पूर्वपदानस्य प्राधान्यं तत् अव्ययी भावः इत्येव चिन्तयतु. तदनन्तरं यदि द्वयोः पदयोः प्राधान्यम् अस्ति, उभयपदार्थप्रधानः द्वन्द्वः. एतस्य तु सामान्य उदाहरणम् अत्र एव दत्तमस्ति, रामकृष्णौ. तर्हि रामः कृष्णः द्वयोः अपि प्राधान्यं खलु अत्र. तर्हि सः द्वन्द्वसमासः. तथैव अन्यानि उदाहरणानि सन्ति यत्र न पूर्वपदस्य न उत्तरपदस्य च प्राधान्यं, किन्तु अन्यस्य कस्यचित् पदस्य प्राधान्यम्. अन्यपदार्थप्रधानः बहुव्रीहि. उदाहरणार्थं पीतं क्षीरं येन सह बालकः. किं करोति बालकः? क्षीरं पिबति. तर्हि येन बालकेन क्षीरं पीतं सः बालकः पीतक्षीरः. तर्हि पीतक्षीरः इत्यत्र पीत इति पूर्वपद, क्षीर इति उत्तरपद. अत्र समासे द्वयोः अपि प्राधान्यं नास्ति, किन्तु कस्यचित् अन्यस्य बालस्य एव प्राधान्यं. स एव विषयः. इत्यस्य विषये कश्चन प्रश्नः?
आं महोदय प्रथमं तत्पुरुषः द्वितीयं बहुव्रीहिः एतादृशम् अत्र विभजनं कुर्वन्ति किल इत्युक्ते अधिकतया तत्पुरुषः भवति किञ्चित् न्यूनं बहुव्रीहिः तस्मात् किञ्चित् न्यूनं तथा अहं किमपि द्वन्द्वः न उक्तवान् खलु महोदय पर्सेण्टेज् वैस् तथा अहं अधिकमिति किमपि न न उक्तवान् खलु आ, तस्य ऊहा इदानीं मास्तु ओ केवलं समासस्य भेदाः के स्थूलतया इत्यस्य एव अवगमनं भवतु तथैव अत्र यत्र यत्र च अन्ये भेदाः अपि दृश्यन्ते तदानीं तस्य च परिचयं करिष्यामः तर्हि एतावत्पर्यन्तम् एते भेदाः अस्माभिः दृष्टाः तेषां विषये कश्चन प्रश्नः अस्ति चेत् चिन्तां कुर्मः नो चेत् अग्रे सरेम आर्डर् मेस्ड् अप् भवति अतः एव महोदय आम् भेदानां विषये प्रश्नः अस्ति वा न तदेव सः एव प्रश्नः अग्रे सरेम अत्र बहवः विषयाः भवितुम् अर्हन्ति अस्माकं समासस्य विषये अध्ययनम् इदानीं न जातं खलु केवलं स्थूलपरिचयम् एव अस्तु तर्हि अस्माभिः किं कृतं संक्षेपरामायणस्य प्रथमश्लोकस्य एव चिन्तनम् अभवत् तर्हि अग्रे झटिति सर्तुं शक्नुमः इतः परं द्वितीयश्लोकः अत्र महोदय प्रथमश्लोकस्य अन्तिम भागं न कृतवन्तः वयं निदर्शनं निदर्शनं सत्यं सत्यं तर्हि निदर्शनम् इत्युक्ते तर्हि एकवारं पुनरेकवारं स्मारयामि प्रायः अत्र मम यां पत्रिकां वयं कृत्वा दृष्टवन्तः तदपि अस्ति अत्र कुत्रचित् एकनिमिषं कुत्र अस्ति एकनिमिषम् प्रथमश्लोकः इत्येव प्रायः एतदेव खलु दृश्यते वा तर्हि अस्माभिः श्लोकं दृष्टमस्ति श्लोकः दृष्टः प्रथमश्लोकः श्लोक अध्ययनसमये काचित् प्रक्रिया अस्ति प्रक्रियायाः विषये अपि चिन्तनं कृतमस्ति प्रथमं किमस्ति पदच्छेदः पदानां छेदः तदपि अस्माभिः दृष्टं पदच्छेद इत्युक्ते यत्र कुत्र सन्धिः दृश्यते सन्धिं विभज्य पदानां रचना पदानां पुनर्रचना न भवति अत्र यत्र च यानि पदानि च सन्ति तानि पदानि येन क्रमेण दृश्यन्ते तेन क्रमेण एव लेखिष्यामः यथा अत्र तपस्वाध्यायनिरतम् अत्र तपः स्वाध्यायनिरतम् अत्र पदानां किमपि पुनर्रचना नास्ति तदनन्तरम् एकमेकं पदं गृहीत्वा तस्य पदस्य कः अर्थः तपस्वाध्यायनिरतं तर्हि अत्र प्रातिपदिकं किं यदि संज्ञापदम् अस्ति चेत् कीदृशं संज्ञापदं तर्हि अत्र अकारान्त पुल्लिङ्ग द्वितीयाविभक्त्यन्तम् एकवचनान्तं पदम् इति अस्माभिः दृष्टमस्ति तपस्वाध्यायनिरतं समस्तपदं चिन्तयित्वा समस्तपदे मध्ये कानि पदानि सन्ति सः भिन्नः विषयः एकमेव पदमस्ति इति चिन्तयित्वा एतत् पदं कीदृशं तर्हि एतस्य पदस्य वचनं किम् एकवचनं का विभक्तिः द्वितीया विभक्तिः लिङ्गः कः पुल्लिङ्गः अन्ते इत्यस्य पदस्य प्रातिपदिके कः वर्णः अकारः तस्मात् कारणात् अकारान्त पुंलिङ्ग द्वितीया विभक्त्यन्तम् एकवचनान्तपदमिति अस्माभिः दृष्टं तथैव अन्येषां पदानामपि पदपरिचयः जातः यदि क्रियापदमस्ति चेत् तत्र अस्माभिः किमपि अन्यत् वक्तव्यमस्ति क्रियापदमस्ति चेत् किं वक्तव्यं क्रियापदस्य प्रयोगः कः लकारः कः पुरुषः कः वचनं किम् इति तदपि वयं जानीमः तदनन्तरं काचित् विशेषप्रक्रिया अस्ति येन च श्लोकस्य अर्थस्य अवगमनं भवति आकाङ्क्षा इति
अत्र अन्याः अपि प्रक्रियाः सन्ति, तस्य विषये इदानीं चिन्ता मास्तु। आकाङ्क्षा इति बहु प्रसिद्धप्रक्रिया, ताम् एव गृहीत्वा अग्रे सरेम। आकाङ्क्षा इत्यत्र किं भवति, आरम्भे क्रियापदं किम् इति प्रश्नः। वदतु महोदय। Exact earth of akanksha in grammar, what does it mean? आकाङ्क्षा मीन्स् अपेक्षितं किम् अस्ति, Expectation. Expectation, intention. Okay. Here we first look at what is intended. Okay. And then we keep on interrogating, thinking of the intention. Like first we think about what is the verb here. Then we think, okay, what is the intent behind this verb? Who is asking? Who is doing this verb action? Then with what object? So always start with the verb. Always start with the verb. Progressively interrogate by asking more questions. Okay. Good. अष्टाध्यायी सूत्रपठनम् अत्र अभ्यासार्थं किमपि प्रयोजनम् अस्ति वा महोदय? कुत्र? सन्धि समासः श्लोकपठनविषये, संक्षेप रामायण अभ्यासविषये इत्युक्ते किमपि कर्तव्यं वा? प्रश्नः न अवगतः महोदय। Whatever we studied in the Ashtadhyayi Sutram and all, how are we applying it in the Sankshepa Ramayanam? It's up to us, but my intent really is to take a short break from Vyakaranam, frankly speaking. But then we will forget if we don't use it, right? You should not. So you should definitely continue your effort, but I don't want you to forget about the glory of Sanskritam also, while you get caught up in the beauty of Vyakaranam. So we can't apply it somewhere inside. I didn't say that. I didn't say that either. Right? It's up to you. There are some sections I'll point out where you can definitely apply. But generally, I want you to also build an appreciation of the vast Sanskrit literature, Sanskritam literature we have. Right? So gain an interest in Sanskritam literature, start reading them, whether it's contemporary or ancient. If we only learned grammar and most of us became really the best grammarians, and in a way end up just being that, I don't think we are serving Sanskritam as much as we could. That is the intent. So it should be a mix of it. So I'll point out where you can dig deeper. Obviously, we should look at the Sandhi wherever Sandhi comes. Try to recap the Sutrani for Sandhi. Prayoga asti chet kaha prayogaha tatra cha kani sutrani iti chintayitum shaknumah. किन्तु केवलं व्याकरणस्य विषये एव चिन्ता भवति चेत् that's not sufficient. In this very first padached, we have to do Sandhi Vichhed anyway. Satyam. So you will get a chance to practice what you learned in Sandhi chapter. Correct. But there is no specific section for us to do it. It just says Shlokaha, Padachetah, Padaparchayah, Akanksha, Anvayah, like that. So we didn't put any section for practicing. So what we could do is, wherever Sandhi is there, right, we can quickly recap the Sutrani. We should definitely try to do that. Okay. That should be inserted before the Padaparichaya. Not like that. Wherever it comes, yes, the Padacheda yatra bhavati. Atra instead of writing, when whoever is doing Padacheda, we can collectively discuss what Sandhis are happening and what the Sutras are. तर्हि अनन्तरं किमस्ति आकाङ्क्षा आकाङ्क्षायाः प्रक्रिया अपि स्पष्टा अस्ति इति मन्ये क्रियापदं गृहीत्वा प्रश्नाः प्रष्टव्याः प्रश्नाः सन्ति तदनन्तरम् अन्वयः इति तु श्लोके साक्षात् यानि पदानि सन्ति तानि पदानि एव उपयुज्य तेषां पदानां पुनर्रचना कृत्वा वाक्यरूपेण यदि वदामः चेत् सः अन्वयः. So you convert it into a text. Prose form from poetry. From poetry. Yes. For example, here paripapracha verb is at the end. Samskrita bhashayam tatha niyama nasti. Ante eva kriyapadam bhavatu iti. Normally whichever way we do, reorder them in a prose form. Anvayah. तदनन्तरं पदार्थः प्रत्येकस्य पदस्य पर्यायी अर्थपदं किमपि यत्किमपि अस्माभिः
अस्माकं ज्ञानमस्ति तम् अनुसृत्य वदामः। तदनन्तरं यानि समानार्थपदानि सन्ति तानि पदानि उपयुज्य भावार्थः इति वक्तुं शक्नुमः। यावत् शक्यं श्लोके साक्षात् यानि पदानि सन्ति तानि उपयुज्य न, किन्तु तेषां समानार्थपदानि यानि सन्ति तानि उपयुज्य वाक्यं रचयामः चेत् भावार्थः इति वक्तुं शक्नुमः। तदनन्तरं निदर्शनम् इति अन्तिमः भागः। तत्र व्याकरणस्य विषये छन्दसः विषये चिन्तयितुं शक्नुमः। कोश इत्युक्ते अन्यानि कानि पदानि सन्ति, तस्य इदानीं दीर्घतया चिन्ता मास्तु। व्याकरणे अपि समासः कः, श्लोके कृदन्तपदानि कानि सन्ति, तद्धितानि कानि सन्ति, कृदन्ततद्धितानां विषये अस्माकं पठनं न जातं पूर्वं, तर्हि तेषामपि चिन्ता मास्तु। अत्र यदि वयं अस्माकं चिन्तनमस्ति चेत् व्याकरणम् इति अंशे सन्धिविषये अपि चिन्तनं कर्तुं शक्नुमः। कः सन्धिः, कानि सूत्राणि इति अत्र चिन्तयितुं शक्नुमः अवश्यम्। अत्र अन्वय's अर्थ is different than in samas we were saying अन्वित। अन्वयः इत्युक्ते सम्बन्धः। Here also it is sambandh। सत्यम्। अन्वयः इत्युक्ते अत्र किं दत्तमस्ति, अन्वयः अस्ति। अन्वय, maybe there are more meanings, but अन्वय normally is relation। ऑर्डर इति प्रक्रिया अस्ति, किन्तु अन्वय इत्यस्य साक्षात् अर्थः कॉन्कॉर्ड, राइट, म्यूचुअल रिलेशनशिप, कनेक्शन, association, तादृशं। Natural order or connection of words in a sentence. Now this is more a contextual meaning. This is what we are using right now. Yes, yes. In a sentence form. But if you look at it, the common theme is really relation, connection. Yes. अस्तु, एतत् स्पष्टं चेत् अग्रे सरेम। तत्र अहं लिंक प्रेषितवान् खलु संक्षेप रामायणस्य। Yes. तर्हि अन्तिमभागः अस्ति निदर्शनम् इति। तत्र एकवारं द्रक्ष्यामः, क्षम्यताम्। तर्हि समासः, अस्मिन् श्लोके यानि पदानि सन्ति तत्र प्रामुख्येन कुत्र भवति समासः इति, whatever we have studied little, based on that let's look at it. प्रथमं पदमस्ति तपस्वाध्याय निरतम्। समासः इत्यस्य विषये प्रथमं पदमस्ति तपः स्वाध्याय निरतम्। अत्र कीदृशः समासः इति प्रश्नः। तर्हि समासस्य के प्रकाराः, जेके महोदय वदतु। तावदेव। उत्तरपदार्थप्रधानः, अन्यपदार्थप्रधानः, उभयपदार्थप्रधानः, पूर्वपदार्थप्रधानः। तर्हि उत्तरपदार्थप्रधानः कः? उत्तरपदार्थ तत्पुरुषः, अन्यपदार्थ बहुव्रीहि, उभयपदार्थ द्वन्द्व, पूर्वपदार्थ अव्ययी भावः। तर्हि उत्तरपदार्थप्रधानः इति पूर्वं वदतु। उत्तरपदार्थप्रधानः तत्पुरुषः समासः। तर्हि अत्र इत्यस्मिन् पदे किं भवति? तपस्वाध्याय निरतम्। तर्हि अत्र द्वयोः समासः खलु, तदपि अस्माभिः पठितम्। अत्र पदत्रयमस्ति। प्रथममस्ति तपस्वाध्याय। अत्र प्रथममस्ति, किमस्ति अत्र प्रथमं? तपस्वाध्याय पूर्वपदं। सत्यं, पूर्वपदं किं? चिन्तनम् एव कुर्मः। अत्र पूर्वपदं किं? तपस्वाध्याय। उत्तरपदं निरतं। तर्हि अत्र समस्तपदस्य अपि विभक्तिः अस्ति खलु।
तर्हि प्रायः अत्र इत्यस्य पदस्य का विभक्तिः? निरतम् इस् द्वितीय विभक्ति। श्लोकं दृष्ट्वा वदतु। आम्, अत्र किमस्ति? तपस्वाध्यायनिरतं द्वितीय विभक्ति। वाग्विदां वरं मुनिर्पुङ्गवं नारदं तपस्वी वाल्मीकि परिपप्रच्छ। कर्तृपदं किमस्ति अस्मिन् वाक्ये? तपस्वी वाल्मीकि। तपस्वी वाल्मीकि परिपप्रच्छ, पृष्टवान्। कं पृष्टवान्? नारदं। कीदृशं नारदं? तत्र विशेषणानि सन्ति। अत्र कति विशेषणानि सन्ति? अत्र त्रीणि विशेषणानि। कानि तानि? प्रथमम् अस्ति तपस्वाध्यायनिरतम्। उत्तमं। द्वितीयं वाग्विदां वरं। सत्यं। तृतीयं वाल्मीकिर्मुनिपुङ्गवम्। मुनिर्पुङ्गवम्। उत्तमं। मुनिर्पुङ्गवम् इति तृतीयं विशेषणं। तर्हि नारदम् इत्यस्य का विभक्तिः? द्वितीय विभक्ति। उत्तमं। तर्हि विशेषणानामपि सा एव विभक्तिः। विशेषस्य या विभक्तिः सा एव विशेषणानाम् अपि। तर्हि तपस्वाध्यायनिरतम् इत्यस्य विभक्तिः द्वितीया विभक्तिः। तर्हि समासस्य विषये यदा उच्यते तत्र किं भवति? आरम्भे प्रथमा विभक्ति एकवचनरूपस्य विषये वदामः, तदनन्तरं विभक्तिविषये। तर्हि किं भवति? अत्र तपस्वाध्यायनिरतं, तस्य प्रथमा विभक्तिरूपं किम्? तपस्वाध्यायनिरतः। उत्तमं। तपस्वाध्यायनिरतः। तपस्वाध्यायनिरतः इत्यत्र पूर्वपदमस्ति तपस्वाध्याय, उत्तरपदं निरत। तर्हि इति अत्र वदामि चेत् तपः स्वाध्याय निरतः, स्वाध्याय निरतः इति प्रथमा विभक्त्यन्तं रूपं। तत्र प्रातिपदिक पूर्वपदमस्ति तपस्वाध्याय, उत्तरपदमस्ति निरत। तस्य च यदि विग्रहवाक्यं कुर्मः चेत् कथं कुर्मः? निरत इस् द प्रातिपदिकं। सत्यम्। इदानीम् अर्थस्य विषये चिन्तनं भवतु। निरतः इत्युक्ते किम्? always उद्युक्तः, तत्र कार्यरतः। सत्यं। निरतः इत्यस्य कः अर्थः? always doing that work. जानन्ति वा सर्वे? absorbed। अस्तु, तावदेव। तर्हि कुत्र, कस्मिन् विषये? न, तपस्वाध्याय इति एकमेव पदं चिन्तयतु खलु। निरतः स्वाध्याये तपस्वाध्याय इति एकमेव पदमपि अस्ति चेदपि समस्तपदस्य का विभक्तिः अत्र? तपस्वाध्याये प्रथमा विभक्ति भवितुमर्हति वा? रामः लक्ष्मणः मिलित्वा कथं वदामः? ओहो, लक्ष्मणौ, राम लक्ष्मणौ। हा, उत्तमं। राम लक्ष्मणौ इति वदामः खलु। पदस्य विभक्तिः वचनं द्विवचनं। तर्हि तेषु निरतः तपस्वाध्यायौ, सत्यं, यथा रामलक्ष्मणौ, तत्र निरतः। तर्हि इत्यस्य सप्तमी विभक्त्यन्तं किं भवति? रामलक्ष्मणौ अस्ति चेत् सप्तमी किम्? रामलक्ष्मणयोः। रामलक्ष्मणयोः। उत्तमम्। एतादृशं स्पष्टं। तर्हि अत्र किं वक्तुं शक्नुमः? तपस्वाध्याययोः निरतः, तपस्वाध्यायनिरतः
अनन्तरं किं भवति अत्र तम् इति आगच्छति. This is more technical way to do this analysis. We will just quickly get introduced and we can look at it in more depth later. Niratam. This is the explanation of tapaswadhyaya niratam. Tapaswadhyayoha niratah tapaswadhyaya niratah, maybe comma or semicolon, tam tapaswadhyaya niratam. स्पष्टं वा? अस्तु. प्रथम विभक्ति रूपं किम् अस्ति इत्यस्य विषये अत्र चर्चा. तपस्वाध्याययोः निरतः तपस्वाध्याय निरतः तं तपस्वाध्याय निरतम् एतादृशम्. तस्मात् पूर्वं किं तर्हि कीदृशः समासः एषः? अत्र प्राधान्यं कस्य? द्वन्द्व अपि अस्ति. निरतं निरतः. यः निरतः सः नारदः. कुत्र सः निरतः? तपस्वाध्याययोः इति अन्यः विषयः. So tapaswadhyayoh itself is samasa. स भिन्नप्रश्नः. तर्हि अत्र इति एकमेव पदम् इति चिन्तयामः चेत् अत्र पूर्वपदं तपस्वाध्याय उत्तरपदं निरतं निरत. अनयोः एतयोः कस्य प्राधान्यं? तत्पुरुषः. कस्य कस्य पदस्य प्राधान्यं? पूर्वपदस्य उत्तरपदस्य? उत्तरपदस्य. निरतः. किमर्थम्? उदाहरणम् अस्माकं स्मरन्ति वा सर्वे? कर्मकुशलः. कुशलः. कुशलम् आह्वयतु. कर्मणि कुशलः. तर्हि अत्र सः अन्येषु विषयेषु अपि कुशलं भवतु. कम् आह्वयतु? कुशलम् आह्वयतु. सः कुत्र कुशलः? कस्मिन् विषये कुशलः? कर्मणि कुशलः. सः भिन्नविषयः. प्राधान्यं कस्य? उत्तरपदस्य. सः एव विषयः अत्रापि. तर्हि अत्र कः समासः? तत्पुरुषसमासः. स्पष्टं वा एतावत्पर्यं? किमर्थं तत्पुरुषसमासः इति? For everybody, is it clear? And we're getting introduced to this through examples. That is my intent here. Okay, we'll not get into too many details, but through examples we'll get introduced to the topic of samasa, so that later when we actually take up samasa for study, it should be a breeze. That's the idea. Okay. तर्हि अन्य किं भवति अत्र? तपस्वाध्याययोः. Right? So here, if you think about tapaswadhyaya, स्वाध्यायो क्षम्यतां, यथा रामलक्ष्मणौ. तर्हि तपस्वाध्यायो इति एकमेव पदं. कः समासः अत्र? द्वन्द्व. द्वन्द्व. किमर्थं द्वन्द्व? द्वयोः अपि प्राधान्यं. द्वन्द्वसमासः यदा भवति तत्र विग्रहवाक्यं कीदृशं भवति? तपश्च स्वाध्यायश्च. तपः स्वाध्यायः. तपः च स्वाध्यायः च तपस्वाध्यायो. रामश्च लक्ष्मणश्च रामलक्ष्मणौ. द्वन्द्वसमासः. महोदय, क्वेश्चन, why not तपाय च स्वाध्याय च? स्वाध्यायः इत्र विभक्ति का अस्ति? चतुर्थी नास्ति. ओके. यथा अध्यायः, प्रथमः अध्यायः. ओके. तत्र चतुर्थी नास्ति. स्वाध्यायः. तपश्च इत्युक्ते किं? तपः च स्वाध्यायः च. द्वयोः द्वन्द्वसमासः. स्पष्टम्? अन्यत् कुत्र अस्ति समासः अत्र एतस्मिन्? मुनिपुङ्गवः. पश्यन्तु अत्र तपस्वाध्यायनिरतं समस्तपदं. तपस्वी अत्र अस्ति वा? नास्ति. वाग्विदां समस्तपदं नास्ति. प्रामुख्येन नास्ति.
वरं नारदं परिपप्रच्छ वाल्मीकि मुनिर्पुङ्गवम् इति समस्तपदम्। मुनिर्पुङ्गवम् अत्र किं भवति? कानि पदानि अत्र? मुनिः तथैव पुङ्गवः। आहत्य किं भवति? मुनिर् पुङ्गवः तं मुनिर्पुङ्गवम्। प्रथमाविभक्त्यन्तं रूपं किं? मुनिर्पुङ्गवः। तस्य द्वितीयाविभक्त्यन्तं रूपं महोदय क्षम्यतां, श्लोके मुनिर्पुङ्गवं नास्ति, मुनिपुङ्गवमेव अस्ति। सत्यं सत्यम्। अत्र मुनिपुङ्गवः अपि समासः किल, अतः प्रातिपदिकमेव स्वीकरणीयम्। सत्यं सत्यं तावदेव। यथा मुनिपुङ्गवं मुनिः नास्ति, सत्यं। तर्हि तस्य मुनिपुङ्गवम् अत्रापि क्षम्यताम्, पुङ्गवम् दोषः जातः। एतावत् खलु। तर्हि मुनिपुङ्गवः कः? तं द्वितीयाविभक्त्यन्तं रूपम् अस्ति इति जानीमः। तर्हि तं पुङ्गवम् इति लेखितुं शक्नुमः। तस्मात् पूर्वं कस्य व्याख्या करणीया? मुनिपुङ्गवः। पुङ्गवः इत्युक्ते किं? श्रेष्ठः। मुनिषु पुङ्गवः, मुनिः पुङ्गवः। श्रेष्ठः। केषु श्रेष्ठः? यथा भवती उक्तवती, मुनिषु। मुनिषु पुङ्गवः मुनिपुङ्गवः तं मुनिपुङ्गवम्। तर्हि अत्र कः समासः? कस्य प्राधान्यं? पुङ्गवः श्रेष्ठः अस्ति, तस्य प्राधान्यं। कुशलः, कर्मणि कुशलः। मुनिषु पुङ्गवः, तर्हि अत्रापि तत्पुरुषः समासः। तावदेव। तर्हि अत्र एकमेव विषयं वदामि। अत्र किं भवति? मुनिषु पुङ्गवः उत्तरपदार्थप्रधानः, तस्मात् कारणात् तत्पुरुषसमासः। स्पष्टं। तर्हि अत्र मुनिषु इत्यत्र का विभक्तिः? सप्तमी बहुवचनमस्तु, किन्तु विभक्तिः का भवति? सप्तमी। तर्हि तत्पुरुषसमासस्य एकः भेदः अस्ति, सप्तमी तत्पुरुषः। अवगतम्? तत्पुरुषसमासस्य एकः भेदः अस्ति, सप्तमी तत्पुरुषः। कदा भवति? एतादृशानि उदाहरणानि यानि दत्तानि तादृशेषु प्रसङ्गेषु सः एव। अन्यानि उदाहरणानि द्रक्ष्यामः अनन्तरं यदा आगच्छति तदा। स्पष्टम्? अन्यत् किमस्ति? छन्दः। अनुष्टुप् इति छन्दः। अनुष्टुप् छन्दस्य विषये अहं प्रायः पूर्वं बहुकालात् पूर्वम् उक्तवान्, पुनरेकवारं वदामि। इदानीमेव वदामि वा अनन्तरं किं कुर्मः? वदतु महोदय। इदानीमेव सर्वे सज्जाः वा? अस्तु अस्तु। तर्हि अनुष्टुप् छन्दस्य विषये अपि एकः श्लोकः अस्ति। अस्माकं सर्वं ज्ञानं श्लोकरूपेणैव अस्ति संस्कृतभाषायां। श्लोके षष्ठं गुरुज्ञेयं षष्ठम् इत्यस्य स्मरणं भवतु। बहु सुलभः उत्तमः श्लोकः। श्लोके षष्ठं गुरुज्ञेयं सर्वत्र रघुपञ्चमं सर्वत्र लघु क्षम्यतां पञ्चमं द्विचतुष्पादयोः ह्रस्वं द्विचतुष्पादयोः ह्रस्वं द्विचतुष्पादयोः ह्रस्वं सप्तमं दीर्घमन्योः
दीर्घमन्योः। किं भवति अत्र? श्लोके षष्ठं गुरुज्ञेयं सर्वत्र लघुपञ्चमं पञ्चमं द्विचतुष्पादयोः ह्रस्वं सप्तमं दीर्घमन्योः मन्ययोः दीर्घमन्ययोः। हा, किं भवति अत्र? पदच्छेदः करोतु इत्यस्यापि कुत्र भवति वा? श्लोके षष्ठं गुरु ज्ञेयं सर्वत्र लघु पञ्चमं द्विचतुष्पादयोः ह्रस्वं सप्तमं दीर्घम् अन्ययोः। कुत्रापि नास्ति सन्धि। क्रियापदं ज्ञेयं ज्ञेयं सत्यं। क्रियापदम् इति चिन्तयितुं शक्नुमः, साक्षात् क्रियापदं नास्ति, कृदन्तं ज्ञेयम् अस्ति इति चिन्तयतु। किं ज्ञेयं? तर्हि अत्र श्लोके हा, अत्र पश्यामः। अत्रैव लिखामि। किं किं भवति अत्र? श्लोके इत्युक्ते कस्मिंश्चिदपि श्लोके किं किं भवतु? षष्ठं गुरु गुरु, लघु पञ्चमं लघु, लघु षष्ठं गुरु पञ्चमं लघु। तथैव प्रत्येकस्मिन् श्लोके कति पादानि सन्ति? कति पादाः? क्षम्यतां, चत्वारः पादाः। चत्वारः पादाः। तर्हि अत्र किम् उक्तमस्ति? द्विचतुष्पादयोः द्वितीये पादे चतुर्थे पादे च सप्तमं ह्रस्वम्। तर्हि अत्र वदामि, इति चिन्तयतु। एतत् किम्? 1 2 3 4 एते वर्णाः, एते प्रत्येकस्मिन् पादे विद्यमानाः वर्णाः इति चिन्तयतु। प्रत्येकस्मिन् पादे विद्यमानाः वर्णाः इति चिन्तयतु। स्पष्टं वा? अत्र किम् उक्तमस्ति इति? चत्वारः पादाः। चतुर्णां पादानाम् उदाहरणमस्ति वा कुत्रापि? अस्मिन् श्लोके एव। उत्तमम्, अत्र एव अस्ति। अत्र कति पादाः? चत्वारः पादाः। तर्हि अत्र किम् उक्तमस्ति? उदाहरणार्थं यद्यपि चिन्तयामः, गुरुः इति रेड् चिन्तयतु, लघुः इति हरित वा किमपि अन्यत्? ब्लू, नीलवर्ण। उत्तमम्। तर्हि किम् उक्तमस्ति? श्लोके षष्ठं गुरुज्ञेयं। षष्ठम् इत्युक्ते प्रथमे पादे षष्ठः अत्र गुरुः भवतु। यत्र कुत्रापि षष्ठः वर्णः अस्ति श्लोके, सः वर्णः गुरु भवतु। अत एव सर्वत्र इति अस्ति वा महोदय? किमर्थं? किं पुनरेकवारम्? अतः एव सर्वत्र इति अस्ति वा? सत्यं, सर्वत्र इत्युक्ते सर्वेषु पादेषु। पञ्चमं किं भवतु? लघु। पञ्चमं लघु भवतु। एष वा? स्पष्टतया दृश्यते वा काण्ट्रास्ट्? अस्तु। तदनन्तरं द्विचतुष्पादयोः द्वितीये चतुर्थे पादे सप्तमं ह्रस्वम्। तर्हि सप्तमम् अत्र किं भवतु? पीतम्।
न ह्रस्वम् इति लघु इत्येव चिन्तयतु। ह्रस्वं रैट् सप्तमम् इस् लघुवत् एव चिन्तयतु। ह्रस्व लघु अनयोः समाना व्याख्या इति चिन्तयतु। दीर्घम् अन्ययोः इत्युक्ते कुत्र? रेस्ट् आफ् दम् एकं द्वे त्रीणि चत्वारि न सप्तमम्। एतत् सर्वं सप्तमस्य विषये अस्ति। प्रथमे पादे तृतीये पादे तावदेव सप्तमं गुरु। द्वितीये चतुर्थे पादे सप्तमं ह्रस्वम्। दीर्घम् अन्ययोः द्वितीया विभक्ति बहुवचनं। तर्हि प्रथम तृतीययोः पादयोः। तर्हि अत्र सप्तमं किं भवति? सप्तमी विभक्ति द्विवचनं वा? सत्यम्। दीर्घम् अत्र स्पष्टम्? एतावत्पर्यन्तं श्लोकस्य कः अर्थः इति स्पष्टं वा सर्वैः कृते? द्विचतुष्पादयोः सप्तमी द्विवचनरूपम् इति। तर्हि द्वितीये पादे चतुर्थे पादे सप्तमं ह्रस्वम् ब्लू। अन्ययोः इत्युक्ते द्वितीय चतुर्थे एंड सप्तमी बिकम्स ह्रस्वः। न द्विचतुष्पादयोः प्रथमपादः द्वितीयपादः तृतीयपादः चतुर्थपादः। द्विचतुष्पादयोः इत्युक्ते द्वितीये पादे चतुर्थे पादे सप्तमं ह्रस्वम्। सत्यम्। अन्ययोः इत्युक्ते प्रथमे पादे तृतीये पादे तयोः दीर्घं किं सप्तमम्। स्पष्टं? सप्तमस्य विषये एव अत्र उक्तमस्ति। दीर्घ and there it is ह्रस्वम् सप्तमं। What about the others? 1, 2, 3, 4? Doesn't matter. These are the identifying characteristics 5, 6, 7. Others don't matter for Anushtup. What matters is प्रत्येकस्मिन् पादे कति वर्णाः? अष्टवर्णाः एव। अष्टवर्णाः एव। तत्र अन्यत् किमपि भवितुं नार्हति। अत्र 9 भवतु अत्र 7 भवतु एतादृशं नास्ति। परन्तु तादृशं न उक्तम्। अस्ति वदामि तस्य विषये अपि। किम्? अष्टम प्रतिपादे अत्र उक्तं नास्ति। इत्यस्मिन् श्लोके उक्तं नास्ति। नास्ति अत्र तस्य किं? सप्तमम् एव अस्ति अतः अष्टमम् इति चिन्तयामः वा? तथा किमपि नास्ति। इत्यस्मिन् श्लोके कति वर्णाः भवेयुः इति उक्तमस्ति वा? 8, 9, 10, 15 किमपि नास्ति। तर्हि तस्य विषये अत्र उक्तमेव नास्ति। तस्य ऊहा अपि मा कुर्वन्तु। Mother, is this only for Anushtup Chand? सत्यं सत्यम्। अनुष्टुप छन्दसः एव नियमनम् अत्र भवति। केवलम् अनुष्टुप छन्दसः विषये लक्षणम् एतत्। एतत् लक्षणं केवलम् अनुष्टुप छन्दसः विषये एव। स्पष्टं? तर्हि अत्र लघुगुरु ह्रस्वदीर्घ इत्युक्ते किम् इत्यपि प्रश्नः जायते खलु। तस्य विषये च अन्यः एकः श्लोकः अस्ति। एकनिमिषम्। कुत्र अस्ति सः? सुलभतया प्राप्यते चेत् वदामि, न चेत् अनन्तरं प्रेषयामि। सर्वं श्लोकरूपेणैव खलु। अर्थः तु वक्तुं शक्नोमि, किन्तु तस्य विषये श्लोकः अस्ति। श्लोकं वदामि चेत् अस्ति अत्रैव। एकनिमिषम्। अत्र अस्ति। अत्र तदापि लिखामि इति। This is interesting topic, right? Very interesting. It's like a math. Okay, but that doesn't mean it's interesting for everybody. It could be less interesting in that way.
So Mahoday, is Bhagavad Gita also written in Same. Most of Bhagavad Gita. Most of it. Most of it. Except some, their meter is different. We can. Sanyuktadyam dirgham sanuswaram. How are you doing on time? Half an hour. Okay, good. Sanuswaram visarga sammishram. Visarga sammishram. Vidneya aksharam guru. Vidneya maksharam guru. Padantastham vikalpena. Iti श्लोकः. इत्यस्य श्लोकस्य प्रयोजनं किम्? ह्रस्व दीर्घ लघु गुरु इत्युक्ते किम् इत्यस्य व्याख्यानं भवति अत्र. अत्र ह्रस्व दीर्घ लघु गुरु इत्यस्य लघुगुरु इत्यतेषां न भवति, किन्तु ह्रस्व दीर्घस्य. तस्मात् पूर्वम् एकवारं लघुगुरु इत्युक्ते किम् इति चिन्तयामः चेत्, इति वयं जानीमः एव, माहेश्वरसूत्राणि यदा अस्माभिः पठितानि तत्र ह्रस्व दीर्घ प्लुत इति पठितं खलु. ह्रस्व दीर्घ प्लुतः स्मरन्ति वा न? अस्तु. तर्हि लघुवर्णाः के सन्ति? के सन्ति वदतु. आ इ उ ऋ लु. एते पञ्चस्वराः. गुरुवर्णाः आ इ उ ऐ ओ औ. लकारस्य दीर्घत्वं नास्ति. लकारस्य नास्ति. ए गुरु अस्ति, नित्यगुरु. तथैव ऐ अपि नित्यगुरु. ओ औ एते दीर्घस्वराः. गुरुवर्णाः दीर्घस्वराः. लघुवर्णाः लघु अथवा ह्रस्वस्वरः. एते ह्रस्ववर्णाः. एते दीर्घवर्णाः इति अस्माभिः पठितमस्ति. तर्हि ह्रस्ववर्णानां लघु इत्यपि संज्ञा अस्ति. ह्रस्ववर्णाः एव लघु अपि. तस्य विषये अपि सूत्राणि सन्ति अष्टाध्याय्यां. ह्रस्ववर्णाः लघु दीर्घवर्णाः गुरु इत्यपि स्पष्टतया उक्तमस्ति अष्टाध्याय्यां. तस्य विषये इदानीं चिन्ता मास्तु. But we can relate to this. Guru means bigger here, not guru as in guru. Guru iti nasti, atra visarga nasti. Atra visarga nasti. Guru, natu guruhu. Guru. Laghu guru. Spashtam va? Small and big, that's all. Sanyapadam. Naam. Tari rasva varnaha tesham laghu sanya asti. दीर्घवर्णानां गुरु संज्ञा अस्ति. सिंपल सब्जेक्ट. क्लियर? सर्वे एकवारं वदन्तु. सर्वे न वदन्ति किमपि. अस्तु महोदय. Give me some indication if this is making sense. ह्रस्ववर्णाः लघु, दीर्घवर्णाः गुरु. एतत्तु स्पष्टमेव. However, अन्ये अपि अन्यतपि किंचित् अस्ति यत्र लघुगुरु इति संज्ञा भवतु इति अनेन श्लोकेन उक्तमस्ति. तत् किं? तर्हि संयुक्ताद्यं दीर्घम्. संयुक्ताद्यं दीर्घम् इत्युक्ते किं? संयुक्त आद्यं. संयुक्त इत्युक्ते किं? अनुस्वारः आवश्यकं वा महोदय? न. संयुक्त इत्युक्ते
सयुक् सयुक् इति अस्ति। युबि महोदय वदतु। कॉम्बिनेशन तावदेव व्यञ्जनानां बहुवारमस्ति खलु संयुक्त क त अत्र ककार तकार महोदय, you forgot to put that upasarga in the sa. It says sayukt now. In the sayukt, samyukt, right? That's what she was saying, I guess. अच्छा संयुक्त। अत्र ककार तकार इति संयुक्त वर्णः, ककार तकार आकारः। अत्र ककार तकारयोः मध्ये स्वरः नास्ति। स्पष्टं? ककार तकारयोः मध्ये कश्चन स्वरः अस्ति वा? नास्ति। तर्हि एषः संयुक्तवर्णः ता इति। स्पष्टं? सिंपल। सकार वकार आकारः स्वा संयुक्तवर्णः। श्रम शकार रेफः अकारः संयुक्तवर्णः। लकार पकार एकारः लबे संयुक्तवर्णः। एतद्वयं जानीमः। क्ष इति किं संयुक्त कथं? अन्ये के सन्ति वदतु एकवारं। ककार मूर्धन्य शकार क्ष अकारः। उत्तमं। तर्हि ज्ञे शैलजा पेम्माराजु महोदय वदतु, संयुक्तवर्णः अस्ति वा एतत्? जा न्या जकार यकार एकारः। एकारः। तर्हि अन्यत् स्मिता महोदय वदतु, अन्यत् किमपि संयुक्तवर्णः अस्ति अत्र? अन्यत् विकल्पेन लकारः पकारः एकारः। उत्तमं। तस्मात् पूर्वं सकारः थकारः अनुस्वारः। अकारः अकारः अनुस्वारः। अनुस्वारः। चत्वारः वर्णाः। तस्मात् पूर्वं नकारः तकारः अकारः। उत्तमं। तर्हि एतेषु श्लोकेषु एतस्मिन् श्लोके एव बहवः संयुक्तवर्णाः दृश्यन्ते। स्पष्टं? तर्हि अत्र किम् उक्तमस्ति? संयुक्त आद्यं दीर्घम् इत्युक्ते यत्र कुत्रापि संयुक्तवर्णः दृश्यते तस्मात् पूर्वं यः स्वरः सः दीर्घः। तस्मात् पूर्वम् एकः वदामि। लघु गुरु ह्रस्व दीर्घसंज्ञा केवलं स्वराणां न तु व्यञ्जनानां। स्पष्टं? लघु गुरु ह्रस्व दीर्घ इति संज्ञा केवलं स्वराणां न तु व्यञ्जनानां कदापि। यकार यकार इति अस्ति तत्र मा गच्छतु। अत्र अनुष्टुप् छन्दसः विषये किम् अस्ति? लघु गुरु ह्रस्व दीर्घः एताः संज्ञाः केवलं स्वराणाम् एव न तु व्यञ्जनानां। स्पष्टं? तर्हि अत्र किम् उक्तमस्ति? संयुक्ताद्यं दीर्घम् इत्युक्ते यत्र कुत्रापि संयुक्तवर्णः अस्ति तस्मात् पूर्वं यः स्वरः सः स्वरः दीर्घः इति चिन्तनीयः। अर्थः स्पष्टः? अत्र पश्यतु, अत्र संयुक्ता, अत्र एषः संयुक्तवर्णः खलु? अस्ति वा नास्ति? अस्ति। तस्मात् पूर्वं कः स्वरः? उकारः। एषः उकारः दीर्घत्वं प्राप्नोति। अनन्तरम् अत्र उदाहरणं पश्यतु। श्रम। अत्र श्रम इति संयुक्तवर्णः वयं जानीमः। तस्मात् पूर्वं ह्रस्व इकारः सः अपि दीर्घत्वं प्राप्नोति। अत्र पश्यतु, क्ष इति अस्ति। क्ष इति संयुक्तवर्णः। तत्र स्वरः किम् अस्ति? कः अस्ति? इत्यस्मिन् संयुक्तवर्णे स्वरः कः? अकारः। अकारः ह्रस्व अस्ति वा दीर्घ अस्ति? ह्रस्व अस्ति। तर्हि क्ष इत्यस्य लघुत्वं वा गुरुत्वं, ह्रस्वत्वं वा दीर्घत्वं? लघुत्वं। लघुत्वमेव। यद्यपि एषः संयुक्तवर्णः तथापि इत्यस्मिन् संयुक्तवर्णे अकारः अस्ति। अकारः ह्रस्ववर्णः। किन्तु एषः संयुक्तवर्णः अस्ति इत्यस्मात् कारणात् तस्मात् पूर्वं यः स्वरः तस्य दीर्घत्वं।
तर्हि अत्र म इत्यत्र यः अकारः अस्ति तस्य दीर्घत्वम्. दीर्घत्वं Where? In counting. Here we are counting, right? Separately, when we are identifying which is rasva, which is dirgha, there it is making a difference. But in this sutra, it is not following the rule. Which sutra? The one we are looking at. Why? It's not written like that. That's what. Dirgham is No. not included in the. Here. Yes. No. See, अत्र किमस्ति इत्यस्य मा चिन्ता मास्तु. किं कुर्मः अत्र एषः श्लोकः अस्ति खलु. किमपि श्लोकम् अस्ति चेत् तत्र एतस्य योजयामि. अत्र कति वर्णाः सन्ति प्रथमे पादे? गणयतु, कश्चन गणयतु. के ते? श्लो, के, श, ष्ठं, गु, रु, ज्ञे, यम्. क्लियर्? अष्टवर्ण. तर्हि श्लो अत्र कः स्वरः? स्वरः कः? ओ. द्वितीये? एकार. तृतीये? अकार. अकार. चतुर्थे? उकार. अकार. षष्ठम् अनुस्वार भवति किन्तु स्वरः कः? अकारः. अनन्तरम्? उकार. अनन्तरं? गुरु. No, that is u. एकार. अनन्तरम्? अकारः. अस्माकं ध्यानं किमस्ति? ओकारस्य किं? लघु वा गुरु वा? गुरु. गुरु खलु. दीर्घ वा ह्रस्व इति वदतु. दीर्घ. अनन्तरं? दीर्घ. अनन्तरं? लघु. ह्रस्व. अनन्तरं? ह्रस्व. दीर्घ. Good so far? Yes. This is the first pass. तदनन्तरं किम् उक्तमस्ति? सर्वत्र तदा एव न. अन्ये अपि नियमाः सन्ति. के यत्र श्लोके संयुक्तवर्णः अस्ति तस्मात् पूर्वं यः स्वरः तस्य दीर्घत्वम्. अत्र कुत्र कुत्र संयुक्तवर्णाः? श्लो. किन्तु तस्मात् पूर्वं किमपि अस्ति वा? नास्ति. चिन्ता मास्तु. अग्रे सरेम. के, श, ष्ठम्. ष्ठम् इत्यत्र किम् अभवत्? संयुक्तवर्णः. तर्हि तस्मात् पूर्वं यः अकारः अस्ति तस्य दीर्घत्वम्. स्पष्टं? तथैव अग्रे ष्ठं, गुरु, ज्ञे. संयुक्तवर्णः कदा भवति महोदय? That's my question. What do you mean? This is we're still counting. See, we're still identifying which is rasva and dirgha. Oh, so it is in the sense chanda. Whether Anushtup Chand, this is complying with Anushtup Chanda or not. So they were separately. We are not changing anything in the sloka itself. Correct? This is about meter. Where as in the meter that dirgha bhavati. Correct. Oh, so here we are identifying. This is all about meter. We are not changing any words in the sloka itself. Okay. That was my confusion. After sh is rasva akara. Yeah, correct. This one. Correct. But this one, shtham, is sanyukta. Okay. Correct. Yes. Previous to that, whatever is there, if it was already dirgha, no problem. But if it was rasva, then we have to call it as dirgha. Okay. Oh, we call it, but it's not made into dirgha though. No, you don't change anything. It's not made in sloka. That's what my confusion. You don't change anything with the sloka. This is to help with the pronunciation. Yes. This is the meter singing. Yeah. This is in your territory. Okay, I got it. So now here dne. Dne is what? Dne is also sanyukta. Therefore, whatever comes before that, this becomes dirgha. Okay. So instead of calling dirgha, can we do guru because that's the term? Guru and dirgha samanam artham eva chintayatu. Rasva lagu samanam, dirgha guru samanam. Settled? Okay.
अनन्तरं किं भवति सानुस्वारं मीन्स् विच एवर् इस् अनुस्वार सहितः सः अपि दीर्घः अनुस्वारम् अस्ति चेत् दीर्घ अत्र किं भवति यम् यम् So if इत्यत्र you किं chant this one, विल् गेट् देर् यम् इति किम् अस्ति अनुस्वारम् अस्ति तदपि दीर्घ यद्यपि अकारः अनन्तरं विसर्गसम्मिश्रं विसर्गः अस्ति चेत् तदापि दीर्घत्वं गेट् इट् सो दीर्घत्वं कदा कदा भवति यदि वर्णः साक्षात् दीर्घः अस्ति आ इ उ ऋ ए ऐ ओ औ एतेषु कश्चन अन्यतमः अस्ति चेत् नेचुरली नैसर्गिकतया एव सः दीर्घत्वं गुरुत्वं प्राप्नोति दैट इज सिंपल तदनन्तरम् अन्ये अपि प्रसंगाः सन्ति यदि संयुक्तः वर्णः अस्ति तर्हि तस्मात् पूर्वस्य अनुस्वारसहितः अस्ति तर्हि तस्य विसर्गसम्मिश्रितः अस्ति तर्हि तस्य अपि दीर्घत्वं भवति दीस् आर् एडिशनल रूल्स सामान्यतया किम् एतेषु कश्चन स्वरः अस्ति चेत् सः दीर्घः इति वयं जानीमः तदनन्तरं दीस् आर् कोरोलरीस् एडिशनल रूल्स स्पष्टम् तदनन्तरं विज्ञेयम् अक्षरं गुरु पादान्तस्थं विकल्पेन पादान्तस्थं यत्किमपि अस्ति सः विकल्पेन गुरुत्वं प्राप्नोति this will actually come handy if you are doing Bhagavad Gita chanting at the end there is only kadachit hrasvatvam asti and some people chant longer and people complain that's not right and all of that but here it is clear tadapi gurutvam prapnoti normally when the ending of a Bhagavad Gita shloka is only halanta padam asti चिन्तयतु अहं दर्शयामि तर्हि अत्र किम् अस्ति पादान्तस्थं विकल्पेन गुरुत्वम् अन्तिमपदं यद्यपि ह्रस्व अस्ति तस्य विकल्पेन गुरुत्वं भवितुम् अर्हति okay so forget about that part for the moment because 8th letter we are not even worried about anyways so this is not that critical तर्हि एतत् स्पष्टं संयुक्ताद्यं सानुस्वारं विसर्गसम्मिश्रं दीर्घं clear okay now if you apply this one prathama pade right we are taking this one so what does it say 1 2 3 4 don't worry about it whatever it is right 5 6 7 rasva dirgha dirgha bhavati va na bhavati atra bhavati va na bhavati 5 rasva 6 7 dirgha 6 7 are red correct yep that's what happened therefore this is Anushtup compliant if you went by the original this won't be if you went by the original whatever counting we had like for example this one got dirghatvam which one this one this u why because of ne being sanyukta get it yes if this did not get dirghatvam if this was rasva as before then this would not be compliant okay now what happens is when you actually chant those who sing they will know that in order to say shtham this sh has to be emphasized you cannot say shtham it has to be shashtham sh has to be emphasized now this is guru dneyam tathanavati guru dneyam the ru has to be emphasized in order to pronounce dnya the previous swara has to be emphasized otherwise the ucharanam eva na bhavati shashtham na bhavati khalo shashtham the sh akara in sh this has to be dirgha shashtham the sh naturally gets full volume and not volume is not the right then word. we can make any letter into guru by the way Correct. we pronounce correct not the way you pronounced tasmat anantaram sanyukta akshara bhavet no chet even if it is not there if we just make it guru I mean by Tadeva the bhavati. pronunciation अत्र किम् अभवत् अत्र ज्ञेयम् ज्ञ इति संयुक्तः अस्ति तस्मात् कारणात् यद्यपि अत्र उकारः ह्रस्वः तस्य दीर्घत्वम् अत्र अस्य करिष्यामः स्पष्टं वा एतत् श्लोकं कर्मणि प्रयोगे अस्ति वा स भिन्नविषयः महोदय अस्य करिष्यामः द्वितीयस्य पादस्य
कः अत्र स्वरः? अकारः अकारः अत्र अकारः हम्म, अकारः हम्म, अकारः हम्म, उकार हम्म। अकार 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 तावदेव। अत्र यद्यपि मम इति अस्ति इति अनुस्वारः चिन्तयतु, एषः संयुक्तवर्णः इति चिन्तयतु। अस्य योजना अत्र न भवति। पञ्चमः पञ्चमं सर्वत्र लघु पञ्चमम् अनुस्वारसहित इत्येव चिन्तयतु इत्यस्य। तर्हि अत्र कः न उक्तवान् एतावत्पर्यन्तं? गुरुराज महोदय, अत्र ह्रस्वदीर्घत्वं करोतु। संयुक्त इति किमपि मा चिन्तयतु, केवलम् अत्र ये स्वराः सन्ति तान् दृष्ट्वा ह्रस्व वा दीर्घ वा वदतु। ह्रस्व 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 सर्वे ह्रस्वः एव। हा सत्यं। तर्हि अत्र द्वितीयपादे किं भवेत्? एतादृशं भवेत्। अत्र भवति वा? न भवति खलु? अत्र किम् अपेक्षितमस्ति? षष्ठः गुरुत्वं दीर्घं षष्ठस्य दीर्घत्वम् अपेक्षितम्। 1 2 3 4 किं भवति तस्य चिन्ता मास्तु, अष्टमस्यपि चिन्ता मास्तु। पञ्चम सप्तमः तु ह्रस्व एव भवतु, षष्ठः दीर्घ एव भवतु इति नियमः। तर्हि अत्र यद्यपि सर्वे ह्रस्वाः, अत्र किं जातं? षष्ठस्य ह्रस्वत्वम् इति उक्तमस्ति। साक्षात् अस्ति वा नास्ति द्रक्ष्यामः। अत्र पञ्च 1 2 3 4 5 6 seventh one is संयुक्त। तस्मात् कारणात् पञ्चमस्य षष्ठः किं भवति? दीर्घत्वं। तर्हि एतत् किं भवति? दीर्घत्वं प्राप्नोति। अन्यत्र एतस्य दीर्घत्वम् अस्ति वा कस्यचित् कारणात्? नास्ति। तथैव सर्वत्र अत्र भवतु। लघु घु इत्यस्य दीर्घत्वं भवितुम् अर्हति वा? 1 2 3 4 5 counting is okay or no? I line it up properly. एतत् स्पष्टम्? अत्र सर्वत्र I'll break it. सर्वत्र शब्दस्य I think its lining is a little harder. गणना नास्ति एव। Let me just fix it as before. So सर्वत्र इत्यस्य गणना नास्ति, ल इत्यस्यपि किमपि चिन्ता मास्तु। पञ्चमः किमस्ति? घु। घु इत्यस्य ह्रस्वत्वम् एव अपेक्षितम्। तत् ह्रस्वत्वम् एव भवति वा केनचित् कारणेन दीर्घं भवति? न भवति। हा तावदेव। तथैव सप्तमः ह्रस्व एव भवतु इति उक्तमस्ति। पञ्च अत्र ह्रस्व अस्ति। अष्टमं किमस्ति? मम इति चिन्तयतु। I think this might be confusing for our discussion इति चिन्तयतु। उ अनन्तरं परे संयुक्ताक्षरं नास्ति, अतः एव ह्रस्वत्वमेव, तत्र परिवर्तनं न भवति, तावदेव। स्पष्टं? सप्तमः ह्रस्व एव अस्ति। पञ्च अत्र अकारः ह्रस्व ह्रस्व। मम अनुस्वारसहितमस्ति, तस्य दीर्घत्वं भवति। गुरु अनुस्वारः अस्ति, तस्य दीर्घत्वं भवति, गुरु इति वदामः। किन्तु तस्य किमपि चिन्ता नास्ति अत्र। स्पष्टं? तथैव अत्रापि पश्यतु। सर्वत्र सर्व अत्र किं भवति? रकार रेफः वकारः कार संयुक्तवर्णः। तेन किं कस्य दीर्घत्वं? प्रथमस्य। आम् सत्यं। तर्हि एतस्य दीर्घत्वं स्पष्टम्। अनन्तरं द्वितीयस्यापि दीर्घत्वं। सत्यं सत्यं। त्र तर्हि एतस्य किं भवति? एतस्यापि दीर्घत्वं। गुरु दीर्घत्वं गुरुत्वं समानमेव। स्पष्टं? तर्हि अत्र किमपि भवतु चिन्ता नास्ति। अस्माकं लक्ष्यं कुत्र अस्ति? एतेषाम् एतादृशं लघुगुरुत्वं भवतु इत्येव नियमः। स्पष्टं? तदा भवति एव अत्र।
हा तर्हि अनन्तरं विद्यामहोदय अत्र वदतु एकवारं कति पदाः अक्षराः कति वर्णाः सन्ति अत्र प्रथमं तत् अष्ट के ते पृथक्तया वदतु आम् दकारः हलन्तः तो न न न न पृथक्तया वर्णाः वदन्तु यथा श्लो अस्तु श्लो वदामि के श ष्ठम् एतादृशम् द्विचदुष्पादयोः तदेव न न पृथक्तया एकमेकं उक्त्वा तस्य अन्ते कः स्वरः इति वदतु यथा अस्तु द्वि अकारः इकारः न तथा न महोदय अहं वदामि श्लो ओ के ए श अ ष्ठम् अ गु उ रु उ ज्ञे ए यम् अ अष्टवर्णाः अत्र वर्णः इत्यस्य संज्ञा भिन्नतया भवति अत्र यथा अस्माभिः पूर्वं किं पठितमस्ति श्लो इत्यत्र शकार लकार ओकार इति त्रयवर्णाः इति तत् तु सत्यमेव किन्तु छन्दसः विषये वर्णः इत्युक्ते श्लो इति एकमेव वर्णः अस्तु वदामि द्वि छ अ तु उ पा आ द अ यो ओ अम् अ र र र अ अम् स्वम् अ अह अ एव अ एव हा स्पष्टं तर्हि एतेषां गणना करोतु ह्रस्व दीर्घ इति रस्व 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 दीर्घ रस्व एकनिमिषम् if I line them up दीर्घ रस्व रस्व एतादृशं तर्हि अत्र अपेक्षितं किम् अस्ति अपेक्षितं पञ्चमवर्णः लघुत्वं हा एतादृशम् अस्ति खलु अत्र षष्ठम सप्ततम दीर्घं भवेयुः एकनिमिषम् इति अपेक्षितम् अस्ति हा पञ्चमरस्व षष्ठः सप्तमः सप्ततमः उत्तमं तर्हि अत्र किं किं भवति षष्ठः दीर्घः तत्तु चिन्ता मास्तु पञ्चमः ह्रस्वः चिन्ता मास्तु सप्तमस्य किमपि अस्ति तदनन्तरम् अन्यत् किमपि भवति वा न भवति इति चिन्तयामः तर्हि आरम्भतः गच्छामः द्वि किं भवति अत्र संयुक्तवर्णः अस्ति किन्तु तस्मात् पूर्वं किमपि नास्ति ह्रस्व एव च नास्ति तु नास्ति श्पाद् पा अस्ति तुष् श्पा इति संयुक्तः तो उकारः तत्र दीर्घः इत्यस्य दीर्घत्वम् इति चिन्तयतु दीर्घत्वं पादयोः किमपि नास्ति तत्र रस् चिन्तयतु योः इति किम् योः इति विसर्गसम्मिश्रणम् अस्ति चेदपि किं भवति दीर्घत्वं भवेत् तर्हि अत्र कः दीर्घः भवति ओकार साक्षात् दीर्घ एव अस्ति तर्हि चिन्ता मास्तु पुनरेकवारं दीर्घत्वं किमपि नास्ति यदि अत्र विसर्गात् पूर्वं दीर्घस्वरः नास्ति चेदपि विसर्ग अस्ति इत्यस्मात् कारणात् तस्य स्वरस्य दीर्घत्वम् अत्र तु ओकारः साक्षात् दीर्घ अस्ति तस्मात् कारणात् किमपि परिवर्तनं नास्ति अग्रे र संयुक्तः अस्ति तस्य प्रभावेन एतस्य दीर्घत्वं भवतु दीर्घत्वमेव अस्ति चिन्ता मास्तु तत्र अग्रे स्व संयुक्तवर्णः तो तस्य पूर्वं रकारः अकारः दीर्घत्वं भवेत् तर्हि एषः अपि यद्यपि ह्रस्वः दीर्घत्वं प्राप्नोति तर्हि अन्ततो गत्वा किं भवति दीदि आगच्छति सम्यक् अस्ति स्पष्टं
पञ्चमवर्णः लघुत्वम् अस्ति, षष्ठमः सप्ततमः दीर्घत्वम् अस्ति। तावदेव। अष्टमः अपि दीर्घत्वम्। अष्टमः अपि दीर्घत्वम्। उत्तमम् उत्तमम्। किमर्थम्? अनुस्वारसहितं। हा, सत्यम्। अनुस्वारम् अस्ति तत्र। तावत्। युबि महोदय। अकार वदतु, स इति वदतु। स अकारः। अकार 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 आम्। अकार मम अकार दीर्घ इकार दीर्घ अकार घ मकार अकार ञ अकार ओकार दीर्घ। तर्हि आहत्य 8 वर्णाः अत्रापि। सत्यं? सत्यं। तर्हि तयोः किं किं ह्रस्व दीर्घत्वं वदतु। अस्तु। ह्रस्व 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 दीर्घ ह्रस्व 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 दीर्घ। Too fast, 1 minute. ह्रस्व दीर्घ एतादृशं खलु। उत्तमं। तर्हि अत्र किम् अपेक्षितमस्ति? एतादृशम्। अस्ति वा नास्ति अत्र एकवारं पश्यतु, कुत्रचित् क्लेशः अस्ति वा? ह्रस्व अस्ति वा एषः? नास्ति. So there is one clear conflict here. Yes. And our interest is here only. तर्हि गच्छामः आरम्भतः। स ह्रस्वत्वं चिन्ता मास्तु, किन्तु आमामां साक्षात् आरम्भे तु ह्रस्व चिन्ता नास्ति, किन्तु अग्रे गत्वा त इति संयुक्त दीर्घ। तेन किम् एतस्य यद्यपि ह्रस्व अस्ति तस्य किं भवति? दीर्घत्वं भवति। अनन्तरं मम इति अनुस्वारयुक्तः दीर्घ। तस्यापि दीर्घत्वम्। अग्रे अर्घ संयुक्त तस्य परिवर्तनं दीर्घ। तस्मात् पूर्वं यदस्ति तस्य दीर्घत्वम्। ईकारस्य दीर्घत्वं तु पूर्वरूपमेव दीर्घमस्ति। चिन्ता नास्ति। अनन्तरं म तस्मात् परं संयुक्तवर्णः। तर्हि एतस्य अकारस्य दीर्घत्वं। तर्हि तेन किम्? एतस्यापि दीर्घत्वम्। अनन्तरम् अग्रे अन्ते तु ञ इति किमपि नास्ति, यथा पूर्वं ह्रस्व एव। किमर्थम्? एषः संयुक्तः नास्ति। योः इति ओकारः अपि अस्ति, विसर्गः अपि अस्ति। द्वाभ्यां कारणाभ्यामपि तस्य दीर्घत्वं। तर्हि एतत् भवतु। तर्हि 5, 6, 7 ह्रस्व दीर्घ ह्रस्व अस्ति वा नास्ति? अस्ति खलु? अस्ति अस्ति। हा, तर्हि अनुष्टुप् छन्दः अस्ति। स्पष्टं वा? This is fantastic science. Everything is counted for. No, this is like really amazing. It's just like calculus. Yes. Another calculus in Sanskrit. तर्हि एते श्लोकाः। श्लोके षष्ठं गुरुज्ञेयं सर्वत्र लघुपञ्चमं द्विचतुष्पादयोः ह्रस्वं सप्तमं दीर्घमन्योः। तर्हि ह्रस्वदीर्घ इत्येताभ्यां व्याख्या अत्र कृता अस्ति। तर्हि सिंपल संयुक्ताद्यम् अनुस्वारसहितं विसर्गसम्मिश्रितं दीर्घत्वं प्राप्नोति। So we apply this when doing the shloka charanam.
So in chanting, this occurs naturally. If this doesn't happen, then it sounds out of tune. Oh, okay. The way it is Dharma constructed. kshetre kurukshetre samaveta yutsavah anushtup chandas. So the intonation that is going up and down, Is that exactly gets messed up if we don't follow this. If this doesn't happen as it is mentioned here, then that gets messed up. That's the whole point. So what it means is that the way the shlokas have been already written, if you just chant them, they automatically, the dirgha and laghu will come out like it is meant to be. Correct. Wow. तत्रापि अनुष्टुप्छन्दसः अपि भेदाः सन्ति. तस्य इदानीं किमपि चर्चाम् आवश्यकी नास्ति. तत्रापि कुत्रचित् इत्यस्यापि अपवादमस्ति, भगवद्गीतायामपि अस्ति. केषुचित् श्लोकेषु तत्रापि एतत् नियमनं न दृश्यते. So there are some exceptions there also. आर्षप्रयोग इति वदामः तत्र. महोदय तदेव अत्र श्लोकान् मध्ये गुरून् हत्वा हि महानुभावान् तत् भिन्नतया तत्र मीटर् भिन्न अस्ति. छन्दस् भिन्नं छन्दः तत्र. ओ अस्तु. बहूनि छन्दांसि सन्ति. शार्दूलविक्रीडित इति सः अपि विषयः. तस्य विषये मम समीपे अस्ति किञ्चित्. अनन्तरं यदि द्रक्ष्यामः, ममापि तत्र बहु पठितं नास्ति, किन्तु अहं किञ्चित् पठितवान् छन्दसविषये. प्रामुख्येन यदि अनुष्टुप् छन्दः जानन्ति चेत् बहुत्र तु एष एव सम्पूर्णं. मिश्रणं भवितुम् अर्हति वा तत्र अनुष्टुप् छन्दः मध्ये? मिश्रणम् इत्युक्ते एतत् अनुष्टुप् छन्दः नास्ति किल तत्र? नास्ति. तत्र वर्णसङ्ख्या अपि भिन्ना अस्ति प्रत्येकस्मिन् पादे. तत्र 11 अस्ति, 8 नास्ति. अस्तु. 11 or 9-11, there are different pairings. तदेव अहं पृच्छामि. तत् मिश्रणं मिश्रणमिति नास्ति. न मिश्रणम् इत्युक्ते अनुष्टुप् छन्दः अनन्तरम् एतत् किम् अस्ति तत् द्वयोः मध्ये भेदः अस्ति. सः भिन्नं छन्दः साक्षात्. अस्तु. वयम् अत्र तु केवलम् अनुष्टुप् छन्दस्य विषये एव दृष्टवन्तः. अन्यानि बहूनि छन्दांसि सन्ति. प्रत्येकस्यापि एतादृशं सर्वं चिन्तनं भवतु. This is a science by itself. Chanda Shastram, like this is a Vedanga actually. One of the Vedangas. Chanda out of 6. This is a very deep science. What we saw is like extremely small tip of the surface. No, my question was they were like Anushtup Chandah, some few slokas, and in between there is another meter change there. So is it possible like, two chandas, right? Like a different chandas in a same shloka. So in the in the same shloka, in the not same in the work. Same shloka in the sense like Bhagavad Gita Yam. Oh yes. And if you look at our Kavyam, every meter has a mood. Every meter has a mood, and they have picked the right meter based on what is to be communicated, the bhava of that. Astu, bhava. Aam. There is a lot of shastra there. Uttamam. Just like raga is there in music, in singing, even the meter itself, which is actually associated with the raga. So the letters and their laghu gurutvam, that is also based on the right mood of those content. So in the same body of work, you will see different things used. Oh, vrishtihi bhavet. Correct. But every shloka will have only 4 pada and 2 lines. तस्य विषये अहं निश्चयेन न वक्तुं शक्नोमि. प्रायः तथा दृश्यते, but not sure. Only 4 padas also. In Bhagavad Gita, some shlokas are 3 lines. That is different. That is grouping. That is grouping based on the meaning. I see.
So between two slokas, somewhere you will say Arjuna Uvacha. That is different. That's based on the meaning. But since pada means quarter, it has to be 4, right? No, not necessarily. Pada is why is it quarter? Sapada panchavadanam. Sapada chatushpada iti grahitva sapada iti quarter, but pada by itself, does it mean 4? Because in the human body also pada means quarter. No. Okay. So let I don't know. So could be. But yeah, shloki also praya bahutra tu chatushpada eva drishyante. But pada necessarily could be quarter. Yep. Astu. एतत् स्पष्टं वा? समयः अपि जातः. स्थगयामः अत्र. तर्हि अन्तिमां प्रार्थनां करोतु कोऽपि. ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते. ॐ शान्ति शान्ति शान्तिः. हरिः ॐ श्री गुरुभ्यो नमः. हरिः ॐ. धन्यवादः. नमः सर्वेभ्यः. धन्यवादाः. पुनर्मिलामः. धन्यवादः. धन्यवाद.